ओम नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता सप्तदशोऽध्याय श्रद्धात्रय विभाग योग। अर्जुनवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाह रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यश्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तपीयन्ते ये तपो जनाः दम्भाहंकार संयुक्तः कामरागबलान्वितः। कर्षयन्तः शरीरस्थं भूतग्राममचेतसः माञ्चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिय यज्जस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रस्या स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रियः। कट्वं ललवनात्तुष्णतीक्ष्णरुक्ष्णविदाहिनः आहारः राजसस्येष्टा दुःखशोकमयप्रदः। यातयामं गतरसं पूतिपरुषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्जो विधिदृष्टो यो युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्यपूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तपयुच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायव्यसनं चैव वाङ्मयं तपयुच्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रह भावसंशुद्धिरित्यत्तप मानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परोत्स्यत् साधनार्थं वा तत्तामसमुदारितं। दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। अदेशकाले यद्दानं पात्रभ्यश्च दीयते असतकृतमवज्ञातं तत्तामसमुदारितम्। ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। तस्मादोमिति उदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्तः सततं ब्रह्मवादिनां। तदित्यनविसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा षट्शब्दः पार्थयुज्यते। यज्ञे तपसि दाने च स्थितिः सदीति चोच्यते कर्म चैव तदर्थ्यं सदित्येवावधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो यः।
इति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योग नाम 17 अध्यायः।